सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। ॐ शान्तिः शान्तिः शान्तिः। पच धातोः निष्ठा प्रत्यये कृते सति निष्ठा प्रत्ययस्य स्थाने व आदेशः भवति। अस्य सूत्रस्य विचारं वयं ह्यः कृतवन्तः। पचोः इति सूत्रं समाप्तं वा? तदनन्तरं सूत्रं वर्तते क्षायोमः। क्षायोमः क्षायः पंचमी विभक्ते एकवचनं, मः इति प्रथमा विभक्ते एकवचनं। क्षयि क्षये इति धातोः निष्ठा प्रत्यये कृते सति निष्ठा प्रत्ययस्य स्थाने म आदेश विधानाय सूत्रमिदं वर्तते। निष्ठा प्रत्ययः इत्युक्ते तवतु प्रत्ययः क्त प्रत्ययः इति उभयोः प्रत्यययोः स्थाने अयम् आदेशः न, अपितु क्त त वर्तते तस्य स्थाने। क्तवतु मध्ये अपि त अस्य स्थाने भवति म प्रत्ययः। यथा क्षयि धातोः क्त प्रत्यये सति क्षायोमः इति अनेन प्रकृतेन सूत्रेण त प्रत्ययस्य स्थाने म आदेशे सति क्षयि म इति स्थितिः। अत्र क्षयि धातुर्वर्तते नः आदेचोपदेशे क्षिति इति अनेन सूत्रेण ऐकारस्य स्थाने आकारादेशे सतिक्षा अग्रे वर्तते म क्षाम इति प्रातिपदिकं प्रथमाया एकवचने भवति क्षामः। क्षामः क्षयि क्षये यः नष्टः इति अर्थः भविष्यति, अस्य नाशं प्राप्तः क्षामः। क्षयि धातुः क्षामः इति रूपम् अभवत्। क्षयति क्षयत क्षयन्ति भ्वादिगणस्य एव अयं धातुः क्षामः इति रूपं भवति। अग्रे भावि इति णिजन्तात् भूधातोः णिच् प्रत्यये कृते सति किं रूपं भवति? भावी। णिच् प्रत्यये कृते सति भावी। भावी इति धातोः निष्ठा प्रत्यये कृते सति भावी त इति स्थितिर्वर्तते। धातु सेट् अस्ति, भावी धातुः सेट् वर्तते, अतः आर्धधातुकस्येड् बलादेः इति सूत्रेण निष्ठा प्रत्ययस्य इडागमः भवति। इडागमे सति इत पृष्ठे वर्तते भावी भावी इत इति स्थितौ णेः लोप विधानाय सूत्रमग्रिमं प्रवर्तते। यतः णेरनिटि इत्यनेन सूत्रेण लोपः तु न भवितुं शक्नोति, यतः इडादि आर्धधातुकप्रत्ययः परे वर्तते, अनिडादि आर्धधातुकप्रत्ययः नास्ति। अतः णेरनिटि सूत्रेण लोपः न स्यात्। अन्येन सूत्रेण लोपविधानाय सूत्रम् इदं प्रवर्तते। तेन सूत्रेण लोपस्तु न भवति, किन्तु इदं सूत्रम् इदानीं णेः लोपं विदधाति। निष्ठायां सेटि निष्ठायां सप्तमी विभक्ते एकवचनं, सेटि सप्तमी विभक्ते एकवचनम्। इटा सह वर्तते इति सेट् तस्यां सेटि निष्ठायाम् इटा सह वर्तते यः निष्ठा प्रत्ययः, तस्मिन् निष्ठा संज्ञके प्रत्यये परे सति णेः लोपः स्यात्। णिच् प्रत्ययस्य लोपः स्यात्। सूत्रेण णिच् प्रत्ययस्य लोपः विधीयते। भावी इत इति स्थितिः आसीत्। अत्र भावी इत्यस्य णेः लोपे सति भाव किम् अवशिष्यते? भाव। अग्रे वर्तते इत, भाव इत भावित इति भवति। सुप्रत्यये कृते सति भावितः इति भवति। भावितः। भावयति इत्युक्ते किं भवति? भावयति कारयति अयम् अर्थः।
कुम्भकारः घटं भावयति भवन्तं प्रेरयति यः उत्पन्नः भवति तं कश्चन प्रेरयति प्रेरयति इत्युक्ते उत्पादयति निर्माति अयमर्थः भावितः शब्दस्य अर्थः न भावितः तो निष्ठा प्रत्ययान्तः वर्तते शब्दः अतः भावितः शब्दस्य अर्थः भविष्यति उत्पादितः निर्मितः अयमर्थः उत्पन्नं कृतवान् भावितः तव तु प्रत्यये कृते सति भावितवत् प्रातिपदिकं किं भवति भावितवत् इति प्रातिपदिकस्य प्रथमा विभक्तेः एकवचने रूपं पुल्लिङ्गे भवति भावितवान् भावितवन्तौ भावितवन्तः इति अपि अत्र ज्ञातव्यं केवलं तप्रत्ययान्ताः शब्दाः तवतु प्रत्ययान्ताः वा शब्दाः पुल्लिङ्गे एव प्रवृत्ताः भवन्ति इति न स्त्रीलिङ्गे अपि एते शब्दाः प्रवर्तन्ते भाविता इत्यपि भवेत् स्त्रीलिङ्गे माला भाविता मालाकारेण माला भाविता उत्पादिता इति स्त्रीलिङ्गे तवतु प्रत्ययान्तस्य रूपाणि भावित वत् प्रातिपदिकं तत्र भवति उगितश्च सूत्रेण गिब् भवति भावितवती भावितवत्यौ भावितवत्यः कृतवती कृतवत्यौ कृतवत्यः माता भोजनं कृतवती पक्ववती वा माता भोजनं कृतवती मया माला दृष्टा मया माला दृष्टा मया गीतिः श्रुता संस्कृत गीतिका श्रुता अहं संस्कृत गीतिकां श्रुतवान् भावितवान् भावितवन्तौ भावितवन्तः भावितवान् अत्र दीर्घ केन सूत्रेण भवति भावितवत् इति प्रातिपदिकं सुप्रत्यये सति उगितचां सर्वनाम स्थाने धातोः इति सूत्रेण उगितचां सर्वनाम स्थाने धातोः सूत्रेण नुमागमः भवति भावितवन्त् भावितवन्त् नुमागमे सति अग्रे सुप्रत्ययः वर्तते अत्र दीर्घविधानाय सूत्रं किं वर्तते भावितवन्त् सर्वनामस्थाने च सम्बद्धौ नान्तं प्रातिपदिकं नास्ति भावितवन्त् तान्तं वर्तते तकारस्य तो भवति सुप्रत्ययस्य हलज्ञाभ्युदीर्घासुतस्य सुप्तं हल सूत्रेण लोपः तकारस्य संयोगान्तस्य लोपः इदानीं यद्यपि नकारान्तं वर्तते किन्तु ततोपि संयोगान्तस्य लोपः इति सूत्रस्य असिद्धेः न लोपः प्रातिपदिकान्तस्य इति सूत्रेण अत्र दीर्घः न स्यात् तर्हि दीर्घः केन सूत्रेण अत्र भवति इति मम प्रश्नः उत्तरं यच्छन्तु भवन्तः सर्वे यः उक्तवान् अहम् अस्मिन् विषये अपि अभिषेक महोदय केन सूत्रेण अत्र दीर्घः भवति भावितवान् अत्र दीर्घः केन सूत्रेण उपधा भूतस्य आकारस्य दीर्घः केन सूत्रेण भवति अत्र न स्मर्यते अत्वसन्तस्य च धातोः अत्वन्तस्य असन्तस्य च उपधायाः धातुभिन्न असन्तस्य उपधायाः दीर्घः स्यात् असम्बुद्धौ सौ सम्बुद्धिभिन्ने सुप्रत्यये परे सति अनेन सूत्रेण अत्र दीर्घः भवति भावितवान् इति रूपं सम्पद्यते भावितवान् भावितवन्तौ भावितवन्तः अग्रे धातुर्वर्तते दृह इदानीं हिंसायाम् इति लिखितमस्ति न वा तत्र दृह हिंसायां किन्तु धातुर्वर्तते दृह वृद्धौ भ्वादिगणस्य धातुर्वर्तते दृह वृद्धौ अस्मात् धातोः निष्ठा प्रत्यये कृते सति दृह निष्ठा प्रत्ययस्य त वर्तते दृह त
इति स्थितिः। होढः इति सूत्रेण किं भवति? ढकार हकारस्य स्थाने ढकारादेशः भवति। दृढ अग्रे वर्तते त प्रत्ययः। त प्रत्ययस्य अपि स्थाने न झषस्तथोर् लोधः। लोधः इति सूत्रेण धकारः। ढकार ष्टुनाष्टुः इति सूत्रेण ढकार धकारस्य स्थाने ढकारः। दृढ ढ दृढ ढ इति स्थितिः। तदनन्तरं किं भवति? ढोढे लोपः इति सूत्रेण एकस्य ढकारस्य लोपे सति दृढ इति रूपं जातं। किन्तु ततोपि अत्र उच्यते दृढ इति शब्दः निपात्यते। दृढ इति शब्दस्य निपातनं क्रियते। तर्हि निपातनस्य अत्र का आवश्यकता इति शङ्का जायते। यदि सूत्रेण एव कार्यं सिद्ध्यति तर्हि अनियमित वस्तुनः प्रतिपादकः यः निपात वर्तते तस्य का आवश्यकता अत्र? किं वदामि ज्ञायते वा? अत्र सूत्रम् अग्रे वर्तते येन दृढ इति शब्दः निपात्यते। दृढ इति शब्दस्य निपातनं क्रियते। निपातनम् इत्युक्ते प्रातिस्विकविधिं विना सिद्धप्रक्रियस्य शब्दस्वरूपस्य निर्देशः निपातनम्। विशेष सूत्रेण विना यस्मिन् प्रक्रिया सिद्धा वर्तते तस्य शब्दस्य निरूपणम् एव भवति निपातनम्। शब्दस्य उच्चारणं, निर्मितशब्दस्य उच्चारणम् एव भवति निपातनं। तत्र नियमानाम् आवश्यकता न वर्तते। निर्मितशब्दः, यथा उदाहरणम् अहं वारं वारं यच्छामि। वयम् अस्माकं गृहे स्थाने पायसं निर्मामः, भोजनं निर्मामः, तदनन्तरं भोजनं कुर्मः। तथा च अन्यत् किं भवति? भोजनशालातः भागीरथी आश्रमात् वा घाटवाले बाबा आश्रमात् भोजनम् आनयामः। तत्र भेदः वर्तते न वा? स्वगृहे निर्माणम्, अन्यस्मात् आनयनम्। अन्यस्मात् यदा आनयनं भवति तदा अस्माभिः किमपि कर्तव्यं नास्ति भोजनं विना, आनीय केवलं खादनं। किन्तु यदि वयं स्वगृहे भोजनं निर्मामः तर्हि तत्र प्रक्रिया वर्तते। तर्हि तत्र सर्वं यत् स्थाल्यानयनं, तत्र अनिलचुल्ल्याः प्रज्वालनं, तस्य उपरि तत् स्थापनं, तैलादिकं प्रक्षेपणं, किं बहूनि कार्याणि सन्ति न वा? तत्र क्रमः वर्तते। किन्तु यदि निर्मितभोजनम् आनीयते चेत् अस्माभिः किमपि कर्तव्यं न वर्तते। यथा निर्मितं तथैव खादनीयं भवति। न तत्र लवणम् अधिकं, तर्हि लवणम् अधिकं वर्तते तर्हि वयं न्यूनं कर्तुं शक्नुमः वा? न, यस्मिन् भोजने पूर्वमेव लवणम् अधिकं तस्मात् वयं न्यूनीकर्तुं न शक्नुमः। स्वगृहे यदा निर्मामः तदा यावत् अपेक्षितं तावत् वयं प्रक्षिपामः। ज्ञायते? स्वगृहे निर्मितभोजने अन्यस्मात् आनीतभोजने च भेदः यथा वर्तते तथैव निपातने तथा च सूत्रैः शब्दसाधने अत्र भेदः वर्तते। सूत्रानुसारेण शब्दस्य सिद्धिः अपरः वर्तते, तथा च निपातनेन शब्दोच्चारणं भिन्नं वर्तते। तत्र सूत्राणाम् आवश्यकता न वर्तते निपातने। तर्हि अत्र दृढ इत्यस्य शब्दस्य सिद्धिः यदि सूत्रानुसारेण एव भवति निपातनकरणस्य का आवश्यकता इति शङ्का अत्र उत्पद्यते। किं वर्तते तस्य समाधानं? दृढ धातुः सेट् वर्तते अनिट् वा? दृढ धातु हन्तेषु दः दिह दुह नः रिह दः दुह दः दिह दुह नः मिह रुह लिह वहोष्टौ धातु सेट् वर्तते। अयं धातु सेट् वर्तते। अतः अत्र किं भवेत्? इडागमः स्यात्। धातोः इडागमः स्यात्, किन्तु इडागमः न कृतः। इडागमस्य अभावः अत्र निपातनेन। तथा च ढलोपे पूर्वस्य दीर्घवर्णः प्रथमस्य ढकारस्य लोपे सति ढकारात् पूर्वः यः अण् तस्य दीर्घः स्यात्। तद्दीर्घः दीर्घादेशः अत्र न कृतः, स दीर्घादेशः अत्र न कृतः। अतः
कार्यद्वयम् अत्र निपातनेन एकं कार्यम् इडाभावः अपरं अण अ, दीर्घस्य दीर्घाभावः दीर्घ ढलोपे पूर्वस्य दीर्घोणः इति सूत्रेण यद्यपि तत्र किं वर्तते अणः इति कथनेन कस्य अणः ग्रहणम् इति अपि नास्ति केवलम् इडागमस्य अभावे निपातनम् इति मन्तव्यमत्र यतः ढलोपे पूर्वस्य दीर्घोणः तत्र अण् इति कथनेन पूर्वस्य नकारस्य ग्रहणं वा लण् इत्यस्य नकारस्य ग्रहणं पूर्वस्य एव नकारस्य ग्रहणं भवति अनुदित सवर्णस्य च प्रत्ययः इति सूत्रं विहाय अन्यत्र सर्वत्र व्याकरणशास्त्रे अण् इति प्रत्याहारः पूर्वनकारेण सिद्ध्यति परनकारेण वा पूर्वनकारेण सिद्ध्यति पूर्वनकारेण यदि अण् प्रत्याहारः सिद्ध्यति चेत् अण् इति प्रत्याहारे ऋकारः आगच्छति कति वर्णाः आगच्छन्ति प्रथम में तो गुरुजी 3 हैं अ इ उ इति एते त्रयः वर्णाः आगच्छन्ति ऋकारः अत्र न आगच्छति अतः दीर्घः तु न प्राप्तः अथ निपातनम् अत्र कस्य निपातनं मन्तव्यम् इडागमाभावस्यैव निपातनम् अत्र बोद्धव्यम् निपातनं क्रियते सूत्रेण अग्रिमेण दृढः स्थूलबलयोः दृढः इति प्रथमा विभक्ते एकवचनं स्थूलबलयोः सप्तमी विभक्ते द्विवचनं स्थूले अर्थे गम्यमाने सति बल इत्युक्ते बलवती बलमस्य अस्ति इति बलम् इत्थं कृतमस्ति सूत्रे बलशब्दस्य अर्थः वर्तते बलवान् स्थूलः इति अर्थः बोद्धव्यः वर्तते अथवा बलवान् अयम् अर्थः बोद्धव्यः अस्य अर्थस्य यदि बोधनं कर्तव्यं चेत् दृढ इति शब्दः निपात्यते स दृढः वर्तते दृढः इत्युक्ते बलवान् स्थूलः इति तु न वक्तुं शक्यते यः स्थूलः भवति स बलवान् वर्तते इति नियमः अस्ति वा कथं भवान् वदति यः स्थूलः तस्मिन् बलं न वर्तते भवान् तं प्रति ईषत् सङ्घट्टनं कृत्वा पश्यतु पतितः भवति स शीघ्रं स्थूले सर्वे ये जनाः स्थूलाः तेषु सर्वेषु बलं वर्तते इति नास्ति केचन स्थूला अपि भवन्ति बलवन्तः अपि भवन्ति केचन स्थूला अपि न भवन्ति बलवन्तः अपि न भवन्ति कश्चन स्थूलः वर्तते किन्तु बलवान् न वर्तते कश्चन बलवान् वर्तते किन्तु स्थूलः नास्ति चत्वारः प्रकाराः अत्र भवन्ति एकः प्रकारः प्रथमः प्रकारः कः स्थूलः अस्ति बलवान् नास्ति द्वितीयः प्रकारः बलवान् अस्ति स्थूलः नास्ति तृतीयः प्रकारः बलवान् अपि नास्ति स्थूलोऽपि नास्ति चतुर्थः प्रकारः बलवान् अपि वर्तते स्थूलोऽपि वर्तते यथा भीमसेनः आसीत् हनुमद्वर्यः वर्तते बलवान् अपि वर्तते दृढः अपि अस्ति स्थूलः अपि अस्ति दृढ इति शब्दस्य अर्थद्वयम् स्थूलः बलवान् इति अनयोः शब्दयोः भेदः वर्तते न वा अनयोः शब्दयोः यः अर्थः वर्तते तत्र भेदः यः स्थूलः स न भवति बलवान् यः बलवान् स स्थूलः भवत्येव इति आवश्यकता न वर्तते अस्मिन् अर्थे स्थूले अर्थे बलवती च अर्थे दृढशब्दः निपात्यते दृढशब्दस्य निपातनं क्रियते दृढः अस्य कः अर्थः दृढशब्दस्य वदतु कः अर्थः दृढशब्दस्य कः अर्थः बलवान् हाँ इतोपि बलवान् एकः अर्थः वर्तते अपरः स्थूलः अर्थद्वयम् अत्र लिखितमेव अस्ति भो दृढशब्दस्य प्रथमः अर्थः वर्तते स्थूलः द्वितीयः अर्थः वर्तते बलवान् इति अर्थद्वये दृढशब्दः निपात्यते दृढशब्दस्य निपातनं क्रियते दधातेर्हिः दधातेः षष्ठी विभक्ते एकवचनं हिः इति प्रथमा विभक्तेः एकवचनं दधातेः डुधाय धारणपोषणयोः धातोः ष्टिप् निर्देशः वर्तते अयं
दुधाय धारणपोषणयोः धातोः हि आदेशः स्यात् निष्ठा प्रत्यये परे सति हि आदेश तादौ किति प्रत्यये परे सति केवलं निष्ठा प्रत्यये न अपितु तादौ किति तकारादौ किति प्रत्यये परे सति दुधाय धारणपोषणयोः अस्य धातोः स्थाने हि आदेशः स्यात् यथा दुधाय धातोः निष्ठाक्त प्रत्यये विहिते सति स्थितिरासीत् धा त धा त अनेन प्रकृतेन सूत्रेण तादि किति प्रत्यये परे सति त प्रत्यये परे सति तवतु वा प्रत्यये परे सति त्वा प्रत्यये वा परे सति किं भवति धा प्रत्ययस्य धा धातोः स्थाने हि इति आदेशः भवति सर्वस्य स्थाने हि आदेशः भवति अनेकाल शित सर्वस्य सूत्रेण सर्वस्य धा धातोः स्थाने हि आदेशे सति हि अग्रे वर्तते त हित किं भवति हित अग्रे सुप्रत्यये कृते सति सुप्रत्ययस्य स्थाने अतोम इति सूत्रेण अमादेशे सति अमि पूर्वः सूत्रेण पूर्वरूपे च सति हितं किं रूपं सिद्ध्यति हितम् अभवत् हितं तथैव इदानीं हितं हितम् इत्युक्ते किं भवति धृतं दुधाय धारण पोषण पोषितं वा धारितम् अर्थः भवति हितं हितं हितकरम् इति अपि अर्थः तस्य वर्तते हितम् इत्युक्ते उपकारकं कश्चन वर्तते भवति हितं तस्मै हितं तस्य कृते हितकरं हितकरण इति तत्र योजना न कर्तव्या अस्ति हितम् इत्युक्ते पोषणम् इत्येव भवति पोषणं धारणं पोषणम् इति अर्थद्वयं भवति तस्य धारणं भिन्नं पोषणमपि भिन्नं धारणं पृथ्वी माता किं करोति अस्माकं सर्वेषां धारणं करोति पोषणमपि करोति इति यदि वयं सस्यादिमाध्यमेन पोषणमपि करोति इति अपि वक्तुं शक्नुमः धारणं पोषणं मातापितरौ किं कुरुतः अस्य शरीरस्य धारणमपि कुरुतः बाल्यावस्थायां पोषणमपि कुर्वन्ति मातापितरः दुदाय दाने धातोः तादि किति प्रत्यये परे सति दथ आदेश विधानाय सूत्रम् अग्रिमं प्रवर्तते दुदाय दाने धातोः तादि कित प्रत्यये परे सति दथ इति आदेश विधानाय सूत्रम् इदं प्रवर्तते दो दध घोः दो इति षष्ठी विभक्ते एकवचनं दो इत्यत्र किं प्रातिपदिकं दो दथ इति प्रथमा विभक्ते एकवचनं घोः इति षष्ठी विभक्ते एकवचनं तर्हि षष्ठी विभक्ते एकवचनं दो वर्तते चेत् दो इत्यत्र प्रातिपदिकं किं दु इति प्रातिपदिकं वा दु प्रातिपदिकस्य षष्ठी विभक्तौ किं रूपं भविष्यति दो इति रूपं वा गुरुशब्दस्य गुरु इति रूपं भवति षष्ठी विभक्तौ गुरोः विसर्गोऽपि तत्र वर्तते अत्र विसर्गः अस्ति नास्ति न तस्य लोपः जातः लोपः न अत्र तु तर्हि यदि विसर्गः भवेत् तर्हि तस्य स्थाने रेफः भवेत् ससशोरुः सूत्रेण केवलं रेफः एव दोर् भवेत् अत्र नास्ति दो इति प्रातिपदिकं दो इत्यत्र प्रातिपदिकं किं चिन्तयित्वा वदन्तु दो इत्यत्र प्रातिपदिकं किं घोः इत्यत्र किं प्रातिपदिकं घोः घी प्रातिपदिकं घी घोः इत्यत्र घो प्रातिपदिकं न हलन्त दकारः भवति अस्तु हलन्ते दकारे सत्यपि दः इति रूपं भवितुं शक्नोति दः इति किन्तु अत्र द इति प्रातिपदिकं न वर्तते घु इत्यत्र किं तत्र घोः इत्यत्र किं प्रातिपदिकं किम् उक्तवान् घो प्रातिपदिकं घु इति प्रातिपदिकम् अहमेव मध्ये उक्तवान् अतः अन्यथा घी इति वदन् आसीत् भवान् अनड्वाहः
घोः घु संज्ञकः यः डुदाय दाने धातुः दा धातोः रूपं वर्तते षष्ठी विभक्तौ एकवचने दा प्रातिपदिकं वर्तते दा दा तस्य षष्ठी विभक्तौ एकवचने किं रूपं दो दः इति दः गतदिनस्य पाठे भवतां यः विषयः आसीत् आतो धातोः आतो धातुः आकारान्तं भसंज्ञकं यद् अङ्गं तस्य तस्य लोपः भवति भवति। विश्वं पातिति विश्वपाः। विश्वपाः विश्वपौ विश्वपाः विश्वपां विश्वपौ अच्छा विश्वपः जी तत्र भसंज्ञायां सत्यां धातोः आकारस्य लोपः भवति न वा हम्म। तथैव अत्रापि दा दा इति एव। धातोः षष्ठी विभक्तेः एकवचने धातोः सुप्रत्यया कथं भवन्ति इति शङ्कायां सत्यां तस्य समाधानम् अत्र अनुकरणं वर्तते षष्ठी विभक्ति एकवचनं कथं दो हा? दो किं भवति पा इत्यस्य एकवचने किं भवति रूपं षष्ठी विभक्ति षष्ठी विभक्तौ गी विश्व किं रूपं भवति तस्य विश्वपे विश्वपे भवति नहीं, कथं विश्वपः विश्वपः भवति न वा अत्र दा इति प्रातिपदिकं तर्हि तस्य किं रूपं दः दः इति रूपं स्यात् न वा स्यात् तर्हि दा धातोः गस् प्रत्यये परे सति गस् प्रत्ययस्य अस् अवशिष्यते दा अस् अस् तदनन्तरं किं भवति आतो धातोः इति सूत्रेण आकारस्य लोपः भवति लोपे सति दा दकारः अवशिष्टः प्रकृतौ जी अग्रे प्रत्यये वर्तते अस् द अस् दस् भवति जी दस् तदनन्तरं सकारस्य स्थाने लो ससजुषो रुः इति सूत्रेण ऋत्वं भवति जी तदनन्तरं हसि च इति सूत्रेण उत्वं भवति अच्छा तदनन्तरं आद्गुणः इति सूत्रेण गुणः भवति गुणे सति भवति दो इति रूपं दो घुसंज्ञकस्य दा इति धातोः घुसंज्ञकः यः डुदाय दाने धातुः तस्य दा इत्यस्य धातोः स्थाने कः आदेशः स्यात् दत् दथ इति आदेशः स्यात् दथ सूत्रे दद् इति लिखितं दद् दद् किन्तु तत्र तत् मूलतः किं वर्तते इति निश्चयेन ज्ञातुं न शक्यते वक्तुं न शक्यते सहसा विचारेण विना दत् यदि भवेत् ततोपि किं तत्र झलां जुषन्ति सूत्रेण तकारस्य स्थाने दकारादेशः स्यात् जी न वा जी दत् दत् झलां जुषन्ति सूत्रेण किं भविष्यति दद् दद् दद हो जाएगा दान्तं यदि वर्तते चेत् दकार तु वर्तते एव दद् जी मम कथनस्य अभिप्रायः अत्र डुदाय दाने इति धातोः स्थाने किं दत् इति तान्तः आदेशः भवति दत् इति थान्तः आदेशः भवति जी दद् दान्तः आदेशः भवति वा दध् धान्तः आदेशः भवति यदि चतुर्षु मध्ये कोऽपि आदेशः अत्र भवितुं शक्नोति सर्वत्र दद् इति एव रूपं भविष्यति तर्हि मूलतः अयं कः आदेशः इति अत्र शङ्का जायते अहं किम् उक्तवान् भवन्तः ज्ञातवन्तः त्वं ज्ञातवान् आदेशः दत् इति तान्तः वर्तते दत् इति थान्तः वर्तते दद् इति दान्तः वर्तते दध् इति धान्तः वर्तते इति शङ्का तर्हि तस्य समाधानं वर्तते अत्र आदेशः थकारान्त एव वर्तते आदेशः थकारान्तः वर्तते कथं यदि तकारान्तः स्यात् जी तर्हि अत्र दीर्घस्य प्रसङ्गः भविष्यति दत्तः इत्यत्र रूपं भविष्यति दात्तः दात्तः तान्ते आदेशे सति दीर्घः भवेत् कथं दीर्घः भवेत् तर्हि तत्र सूत्रमेकं वर्तते दस्ति सूत्रं किं वर्तते दस्ति दस्ति तादौ प्रत्यये परे सति किं भवति दहस्ति एक निमेषः अहम् अद्य एव यदा अहम् अष्टाध्यायीम् आनयामि तदा आवश्यकता न वर्तते यदा न आनयामि तदा आवश्यकता भवति मम पुस्तकं तत्र वर्तते तव समीपमस्ति अष्टाध्यायी आदेशः भवेत् चेत् दस्ति इति सूत्रेण उपसर्गस्य दीर्घः भविष्यति नीतं वीतं
परीतम् इति अत्र दीर्घः भविष्यति उपसर्गस्य दीर्घः इति वर्तते दोषः तान्ते दोषः वर्तते दीर्घत्वम् कथं दीर्घः तत्र सूत्रस्य अर्थम् अहं सम्यक् न बोधितवान् श्वः भवन्तः स्मारयन्तु अहं वक्ष्यामि दीर्घत्वं भविष्यति उपसर्गस्य यदि च दो दद् दान्तः आदेशः अत्र भवेत् दान्तः आदेश दकारान्तः आदेशः भवेत् चेत् कः दोषः वर्तते दान्ते आदेशे सति रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रेण निष्ठा प्रत्ययस्य तस्य स्थाने अपि नकारादेश न आदेशः पूर्वस्य धातोः दकारस्य स्थाने अपि नकारादेशे सति रूपं भविष्यति दन्नः किं रूपं भविष्यति दन्नः रूपम् अपेक्षितं वर्तते दत्तः भविष्यति दन्नः अतः अयम् आदेशः दान्तः इति स्वीकर्तुं न शक्यते अस्तु धान्तः आदेशः यदि स्वीक्रियते चेत् कः दोषः दध् अग्रे वर्तते त तदा अत्र त प्रत्ययस्य स्थाने झषस्तथोर्धोधः इति सूत्रेण त प्रत्ययस्य स्थाने कः आदेशः भवेत् धकार आदेशः भविष्यति धकार आदेशे सति रूपं सेत्स्यति दद्धः झलां झष् झषि इति सूत्रेण पूर्वस्य धकारस्य स्थाने दकार आदेशः दद्धः इति रूपं किम् अपेक्षितमस्ति रूपं दत्तः किं भविष्यति दद्धः कदा एतत् एषा समस्या कदा वर्तते धान्ते आदेशे सति इयं समस्या वर्तते अतः अयम् आदेशः थकारान्तः स्वीकर्तव्यः धान्ते आदेशे स्वीकृते सति अत्र न कोऽपि दोषः वर्तते अतः वृत्तौ किं लिखितं घुसंज्ञकस्य दा इत्यस्य दथ स्यात् घुसंज्ञकः यः डुदाय दाने धातुर्वर्तते तस्य स्थाने दथ इति आदेशः स्यात् कदा तादौ किति प्रत्यये परे सति तकारादौ किति प्रत्यये परे सति डुदाय दाने धातुः घुसंज्ञकः वर्तते घुसंज्ञा विधायकं सूत्रं किम् घूमा स्था जहति शां हरि दादा घदाप् तत्र लिखितं स्यात् दाधा घदाप् इति सूत्रेण किं भवति अत्र घुसंज्ञा भवति घुसंज्ञकः वर्तते दा धातुः घुसंज्ञकस्य दा इत्यस्य स्थाने कः आदेशः स्यात् दथ इति आदेशः स्यात् तकारादौ किति प्रत्यये परे सति दथ इति आदेशे दथ अग्रे वर्तते त दथ त तदनन्तरं किं सूत्रं प्रवर्तते झलां जसोन्ते दत्थ पदान्ते झलां जशः स्युः अत्र पदसंज्ञा न वर्तते दथ इत्यस्य दथ अग्रे वर्तते त किं सूत्रं प्रवर्तते थकारस्य स्थाने तकार आदेश विधानाय सूत्रं किमपि वर्तते संधि कार्याणि बहूनि अपक्वानि सन्ति किं खरी च खरी झलादौ चरः स्युः थकारस्य स्थाने तकार आदेशः भवति खर प्रत्याहारस्थ तकार अग्रे वर्तते दत्ता सुप्रत्यये जाते सति दत्तः इति रूपं दत्तः अभवत् दत्तः दत्तात्रेय भगवतः जन्मदिनं वर्तते अद्य अवतारदिनं प्रकटदिनं दत्तः इति रूपसिद्धिः अस्माकं जाता दत्तः यः अददात् दत्तवान् दत्तः तस्य कः अर्थः भविष्यति अहं भवते धनं यच्छामि तदनन्तरम् अहं दत्तवान् भूतकाले दत्तवान् तस्य अनुवादः कथं कर्तव्यः अददात् अस्य अर्थं जानासि शुद्धकर भवसि त्वम् अददात् अदत्ताम् अददुः अददाः अदत्तम् अदत्त अददाम् अदद्व अदद्म दुदाय दाने धातोः लङ् लकारस्य प्रथम पुरुषस्य एकवचनम् अददात्
दत्तवान् इति अस्य अर्थावबोध दिया दिया अहं तुभ्यं धनं दत्तवान् दत्तवान् अहं तुभ्यं घटः दत्तवान् दत्तवान्। मया तुभ्यं घटः दत्तः। दत्तः। अग्रे लिट् लकारस्य स्थाने विकल्पेन काणच आदेशविधानाय सूत्रं वर्तते लिटः काणज्वा लिटः कानज्वा वसुश्च वदन्तु वसुश्च सूत्रम् वसुश्च हाँ लिटः षष्ठी विभक्ति एकवचनं कानच प्रथमा विभक्ति एकवचनं वा इति अव्ययम् वसुः प्रथमा विभक्ति एकवचनं च इति अव्ययम् लिट् लकारस्य स्थाने विकल्पेन काणच आदेशः स्यात् लिट् लकारस्य स्थाने विकल्पेन काणच आदेशः स्यात् क्वसु इत्यपि आदेशः स्यात् विकल्पेन क्वसु अयमपि आदेशः स्यात् लिटः कानच क्वसुश्च वास्तः लिट् लकारस्य स्थाने विकल्पेन कानच प्रत्ययः क्वसु प्रत्ययश्च भवेतां स्यातां स्तः इति सूत्रेण विधीयते सूत्राभ्यां यथा डुक्रीकरणे धातुर्वर्तते डुक्रीकरणे धातोः लिट् लकारे वीते सति क्री लिट् अग्रे वर्तते लिट् वर्तते अनेन सूत्रेण लिट् लकारस्य स्थाने कानच आदेश विधीयते लिट् लकारस्य स्थाने कानच आदेशः कानच आदेशे सति क्री कानच इति स्थितिः कानच कानच प्रत्ययस्य आन अवशिष्यते किम् अवशिष्यते आन आन इत्यत्रापि लिट्त्वं धर्मः आगच्छति अस्मिन् प्रत्यये किं धर्मः लिट्त्वम् आदेशः स्थानिवद् भवति स्थानिवदादेशो अनल्विधौ स्थानिवदादेशो नल्विधौ सूत्रेण अयं कानचादेशः लिट्वद् भवति तेन किं भवति लिट् लकारे परे सति यथा द्वित्वं भवति लिटि धातो रणभ्यासस्य इति सूत्रेण तथैव कानच प्रत्यये परे सत्यपि धातोः द्वित्वं भवति द्वित्वे सति क्री क्री इति भवति क्री क्री तदनन्तरम् उरत् अभ्यासस्थरिकारस्य स्थाने अकारादेशः भवति अकारादेशे सति रपरकः स अकारादेशः भवति उरन् रपरः कर् क्री कर् क्री हलादिः शेषः कक्री हलादिशेषः सूत्रेण अभ्यासस्थ आदि हल् शिष्यते अन्य हलः लुप्यन्ते कक्री कुहोश्चुः सूत्रेण अभ्यासस्थ कवर्गस्य स्थाने हकारस्य च स्थाने चवर्गादेशः भवति कवर्गस्य स्थाने चकारादेशे सति चवर्गादेशे सति चक्री किमभवत् चक्री अग्रे कः प्रत्ययः आन प्रत्ययः वर्तते चक्री आन आण इति प्रत्ययः कित् वर्तते कानच् कित् अस्ति अतः अत्र गुणः न भवति सार्वधातुकार्धातुकयोः सूत्रेण गुणस्तु प्राप्तः किन्तु किङ् इति च इति सूत्रेण किङ् इति च सूत्रेण अत्र निषेधः भवति निषेधे सति चक्री आन अत्र इको एनचि सूत्रेण यणादेशः भवति चक्राण चक्र आण चक्राण अभवत् चक्राण ज्ञातमेतत् चक्राण तदनन्तरं किं भवति आन इत्युक्ते कानच प्रत्ययस्य नकारः तस्य स्थाने मूर्धन्यनकारादेशः भवति केन सूत्रेण वाङ्नुं व्यवायेपि इति सूत्रेण अणत्वे सति चक्राण सुप्रत्यये कृते सति चक्राण चक्राणः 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 अस्य कः अर्थः वर्तते चक्रे क्री धातुः लिट् लकारे यः अर्थः भवति लिट् लकारान्तः क्री धातोः यः अर्थः वर्तते स एव अर्थः वर्तते चक्राणः अस्य युधिष्ठिरः राज्यं चक्रे युधिष्ठिरः राज्यं चक्रे अथवा युधिष्ठिरः राज्यं चक्राणः इति अर्थः वर्तते चक्राणः अस्य कानच् प्रत्ययः आत्मनेपदम् कानच् प्रत्ययः भवति आत्मने
पदे एव भवति तङ्गाणावात्मनेपदम् अतः किं वर्तते अत्र अयं प्रत्ययः आत्मनेपदी धातोः एव भवति कानच् इति परस्मैपदी धातोः अयं कानच् इति प्रत्ययः न भवति अतः गम्लृगतौ धातुर्वर्तते तस्मात् न भवति अयं कानच् प्रत्ययः अपि तु तस्य किं भवति वसु इत्येव प्रत्ययः भवति वसु प्रत्यय वसु प्रत्ययः तु सर्वेभ्यः धातुभ्यः भवितुं शक्नोति कानच् प्रत्ययः तङ्गाणावात्मनेपदं तङ् प्रत्ययः अथवा कानच् प्रत्ययः शानच् प्रत्ययः केभ्यः धातुभ्यः भविष्यति ये आत्मनेपदिनः धातवः सन्ति आत्मनेपदिनः के धातवः वर्तन्ते ये अनुदात्तङ्गित आत्मनेपदम् अनुदात्त इत् वर्तते येषु धातुषु गकार इत् वर्तते येषु धातुषु स्मर्यते वा सूत्रम् अनुदात्तङ्गित आत्मनेपदं स्वरितङ्गित कर्तृभिप्राये क्रियाफले इति आभ्यां सूत्राभ्यां विहिताः ये धातवः ते सर्वे धातवः आत्मनेपदिनः तेभ्यः एव कानच् इति प्रत्ययः भवति डुक्रीकरणे अयं धातुः आत्मनेपदी वर्तते उभयपदी वर्तते स्वरितङ्गित कर्तृभिप्राये क्रियाफले इत् वर्तते यकार इत् वर्तते अतः अस्मात् धातोः परस्मैपदसंज्ञकाः प्रत्ययापि भवन्ति आत्मनेपदसंज्ञकाः प्रत्ययापि भवन्ति यदा क्रियायाः फलं कर्तारं प्राप्नोति तदा आत्मनेपदं भवति यदि क्रियायाः फलं अन्यं प्राप्नोति तदा परस्मैपदं भवति तङ्गाणावात्मनेपदम् इति सूत्रेण आत्मनेपदसंज्ञकः अयं प्रत्ययः तेन आत्मनेपदी नः ये धातवः तेभ्यः एव अयं प्रत्ययः भवति चक्राणः इति रूपम् अभवत् ज्ञातमेतत् चक्राणः इदानीं क्वसु प्रत्ययस्य उदाहरणं दीयते गम्लृगतौ धातोः क्वसु प्रत्यये कृते सति गम् धातोः क्वसु प्रत्ययं वयं विचारयामः गम् अग्रे वर्तते लिट् लकारः लिट् लकारस्य स्थाने क्वसु अयम् आदेशः भवति वसु अस्य वस् अवशिष्यते कः अवशिष्यते वस् गम् वस् इति स्थितिः तदनन्तरं किं भवति लिटि धातुरणभ्यासस्य इति सूत्रेण द्वित्वं भवति द्वित्वे सति गम् गम् गगम् जगम् कोष्ठु सूत्रेण जगम् जगम् अग्रे वर्तते वस् जगम् वस् इदानीं जगम् तस्य धातोः मकारः वर्तते तस्य स्थाने नकारविधानाय सूत्रम् अग्रिमं प्रवर्तते जगम् वस् इति स्थितिः जगम् अस्य मकारस्य स्थाने नकार आदेशविधानाय सूत्रमिदं प्रवर्तते वोश्च वोः सप्तमी विभक्तेः द्विवचनं च इत्याव्ययम् मान्तस्य धातोः णत्वं स्यात् मकारान्तः यः धातुर्वर्तते तस्य नकार आदेशः स्यात् कदा भवेत् वोः परतः मकारादौ वकारादौ प्रत्यये परतः परे सति वस् वसु इति अयं प्रत्ययः वकारादिः अस्ति न वा अस्ति अस्मिन् प्रत्यये परे सति मान्तः यः गम् धातुर्वर्तते तस्य मकारस्य स्थाने नकार आदेशः भवति अनेन सूत्रेण मकार आदेशे सति किं भवति जगन् वस् जगन् वस् इति प्रातिपदिकं जगन् वस् इति प्रातिपदिकस्य प्रथमायाः एकवचने किं रूपं लिखितं वर्तते जगन्वान् मोनुस्वार सूत्र से अनुस्वार होके फिर यही पर अनुस्वार से प्रसवन से मोनुस्वारः तत्र मान्त पदतः पदं कथं वर्तते तत्र सुप्तिगन्तं येन तिङन्तं कथं तत्र सुप्तिङन्तं पदं किं वर्तते अयं धातु तिङन्त अस्ति सुबन्तः वा अग्रे कृतप्रत्यये वर्तते तिङ् प्रत्यय मध्ये नास्ति सुप्रत्यय मध्ये न वर्तते गम् तस्य पदसंज्ञा केन सूत्रेण सुप्तिगन्तं न सुप्तिं किं सुबन्तः वर्तते अयं गम् धातु तिङन्तः कः प्रत्यय तिङ् तिङ्षु कः प्रत्यय अत्र जातः गम् लिट्
लिट् लकारः लिट् लकार अग्रे वर्तते, पूर्वं नास्ति। प्रत्यय परे सति पूर्वस्य न भवति वा पदसंज्ञा? प्रत्ययान्तस्य पदसंज्ञा वर्तते। हाँ, प्रत्यय। स्वादिष्व सर्वनामस्थाने इति सूत्रेण सर्वनाम स्थान भिन्न स्वादि प्रत्ययः यदा परे वर्तन्ते तदा पूर्वस्यापि पदसंज्ञा भवति, किन्तु तथैव अत्र तु स्थितिर्न वर्तते। स्वादिष्व सर्वनाम स्थाने इति सूत्रमत्र न प्रवर्तते। सर्वनाम स्थान भिन्न स्वादि प्रत्ययात् आरभ्य कप् प्रत्ययान्त पर्यन्ताः ये यादि अजादि भिन्नाः प्रत्ययाः ते यदि परे वर्तन्ते चेत् पूर्वस्य पदसंज्ञा भवति। अयं प्रत्ययः स्वादि प्रत्ययात् अग्रे नास्ति, पूर्वमेव वर्तते। कः प्रत्ययः? पशु प्रत्ययः। तृतीयाध्यायस्य अयं प्रत्ययः। स्वादि प्रत्ययाः कस्मिन् अध्याये सन्ति? 1 4 अष्टाध्यायीं स्वस्य समीपं तु स्थापयतु न्यूनातिन्यूनं। तस्य आवश्यकता भवति तस्याः अष्टाध्याय्या तस्य ग्रन्थस्य। चतुर्थाध्याये सन्ति। स्वादि प्रत्ययः कुत्र वर्तन्ते? चतुर्थाध्याये। वसु प्रत्यय कुत्र वर्तते? तृतीयाध्याये। अतः अस्मिन् प्रत्यये परे सति पूर्वस्य पदसंज्ञा भवेत्? न भवेत्। पदसंज्ञा न स्यात् चेत् मोनुस्वारः इति सूत्रं कथं प्रवर्तेत? तस्य सूत्रस्य प्रवृत्तिर्न भवति। अनेन सूत्रेण अत्र नकारादेशः भवति मोष्ट् इति सूत्रेण। जगन् वस् प्रातिपदिकं किं वर्तते? जगन् वस् इति प्रातिपदिके सति सुप्रत्ययः आगच्छति। जगन् वस् सुवर्तते। क्वसु अयं प्रत्यय उगित् वर्तते। उगित्वात् किं भवति अत्र? उगितचां सर्वनामस्थाने धातोः इति सूत्रेण नुमागमः भवति। जगन् वन्स् जगन् वन्स् अग्रे सुप्रत्ययः। तदनन्तरं किं भवति? शान्तमहतः संयोगस्य इति सूत्रेण अत्र शान्तसंयोगः वर्तते। जगन् वन्स् शान्तसंयोगस्य उपधाभूतः यः अच् वर्तते तस्य दीर्घः भवति। दीर्घे सति किं भवति? जगन् वान्स् अग्रे सुप्रत्ययः। सुप्रत्ययस्य सकारस्य स्थाने लोपः भवति। हल्ज्ञाभ्यो दीर्घा सूतिस्य प्रोक्तं हल् सूत्रेण। का स्थितिर्वर्तते सम्प्रति? जगन्वांस् अर्धसकारः वर्तते तत्र हलन्तसकारः। तस्य संयोगान्तस्य लोपः इति सूत्रेण लोपः भवति। जगन्वान् द्विवचने जगन्वांसौ इति भवति। जगन्वांसौ नकारस्य स्थाने अनुस्वारः भवति नष्टापदान्तस्य झलि सूत्रेण। जगन्वांसौ जगन्वांसः जगन्वांसं जगन्वांसौ अग्रे तथैव नास्ति। अत्र किं भवति? वसोः सम्प्रसारणं। वसु प्रत्ययस्य भसंज्ञायां सत्यां सम्प्रसारणं भवति। सम्प्रसारणे सति वस् प्रत्ययस्य वकारस्य स्थाने उकारः भवति। तर्हि प्रत्ययः वर्तते उस्। कः प्रत्ययः? उस् प्रत्ययः। पृष्ठे प्रकृतिः का अस्ति? जगन्। प्रकृतिः का वर्तते? जगन् किं जगम् एव इदानीं। इदानीं वकारादि प्रत्ययः न वर्तते सः। जगम् अग्रे उस्। जगम् उस् अयं प्रत्ययः कित् वर्तते? गित् वा पित् वा? किमपि नास्ति। कथं भो? वसु प्रत्ययः कीदृशः वर्तते? कित् अस्ति, गित् अस्ति, पित् वा? वसु प्रत्ययः बुद्धा। क्वसु तत्र ककारः इति न वर्तते वा? न ज्ञायते तदपि। प्रत्यय वस् एव अवशिष्यते, तत्र ककारस्य संज्ञा न भवति। केन सूत्रेण? लशक् वदति इति सूत्रेण तत्र ककारस्य संज्ञा वर्तते। तेन प्रत्यय कित् वर्तते? कित्वात् अजादि कित् प्रत्यय परे सति गम धातोः उपधाभूतस्य
लोपविधानाय सूत्रमेकं वर्तते गम हन जन खन घसाम लोप कीन्त्यनङि गम हन जन खन घसाम लोप कीन्त्यनङि अजादौ कितिङिति प्रत्यये परे सति गमादि धातूनाम् उपधाभूतस्य लोपः स्यात्। स्यात्। ठीक। उपधायाः लोपे सति जगम जगम तत्र उपधाभूतस्याकारस्य लोपे सति जग जग्म किमभवत् जगम जग्म अग्रे वर्तते उस् प्रत्ययः उस् प्रत्यये सति जग्मुस् किमभवत् जगमुष जग्मुस् अग्रे शस् प्रत्ययः अस्ति या उस् वर्तते उस् तु क्वस् प्रत्ययस्य सः अवशिष्टः वर्तते अवशिष्टं स्वरूपं क्वस् प्रत्ययस्य वकारस्य स्थाने सम्प्रसारणे सति वर्तते उस् उसु प्रत्यये इदानीं कः अवशिष्टः उस् उस् पृष्ठे प्रकृतिः का अस्ति जगम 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 उस् पुनः जगम इत्यस्य उपधाभूतस्य अकारस्य लोपे सति जगम जग्म जग्म अग्रे उस् जग् उस् जग्मुस् किमभवत् जगमुष जग्मुस् अग्रे पुनः द्वितीयायाः बहुवचनस्य प्रत्ययो वर्तते शस् शस् प्रत्ययस्य अस् वर्तते अस्ति न वा आम्। जग्मुस् अग्रे अस् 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 प्रत्ययस्य यः आकारः सः जग्मुस् अन्तिमे सकारे प्रविशति जग्मुष अग्रे सुप्रत्यये सति जग्मुषः तत्र षत्वकरणाय अपि सूत्रं वर्तते एकं क्वसुप्रत्ययस्य यः स्थाने आदेशभूतः उकारः वर्तते तस्य स्थाने षत्वमपि भवति सूत्रमस्ति न शासि वसि घसीनाञ्च च इति सूत्रेण वस् प्रत्ययस्य सकारस्य स्थाने षत्वं भवति षत्वे सति जग्मुष् अस् जग्मुष् अस् जग्मुषः किं रूपं भवति इति एतद्रूपं कस्यां विभक्तौ द्वितीयायाः बहुवचने रूपं भवति जग्मुषः तृतीया विभक्तौ एकवचने जग्मुषा अजादौ प्रत्यये परे सति सर्वत्र सम्प्रसारणं भवति उपधाभूतस्य आकारस्य लोपः भवति जग्मुषा चतुर्थी विभक्ते एकवचने जग्मुषे पंचमी विभक्ते एकवचने जग्मुषः षष्ठी जग्मुषः जग्मुषोः जग्मुषाम् सप्तमी विभक्तौ जग्मुषी जग्मुषोः इदानीं हलादौ प्रत्यये कीदृशानि रूपाणि भ्यां प्रत्यये वर्तते भ्यां प्रत्यये परे सति प्रातिपदिकं वर्तते जगन्वस् अत्र सम्प्रसारणं न भवति भ्यां प्रत्यये परे सति पूर्वस्य भसंज्ञा वर्तते वा अतः वसोः सम्प्रसारणं सूत्रेण सम्प्रसारणं न भवति हलादौ प्रत्यये परे सति अतः प्रकृतिर्वर्तते जगन्वस् का प्रकृतिः अग्रे प्रत्ययकः भ्यां जगन्वस् भ्याम् इति स्थितौ जगन्वस् अत्र यः अन्तिमः सकारः वर्तते तस्य सकारस्य स्थाने ससजुषो रुः इति सूत्रेण रुत्वं भवति यतः जगन्वस् अग्रे भ्यां प्रत्ययः वर्तते तदा जगन्वस् इति शब्दस्य पदसंज्ञा भवेत् केन सूत्रेण पदसंज्ञा वर्तते स्वादिश्वसर्वनाम स्थाने इति सूत्रेण जगन्वस् इत्यस्य पदसंज्ञा वर्तते प्रत्यय अग्रे अस्ति भ्यां पदसंज्ञा वर्तते इत्युक्ते जगन्वस् अयं सकारः पदान्ते अस्ति न वा अस्ति पदान्तस्य सकारस्य स्थाने ऋत्वं भवति ससजुषो रुः इति सूत्रेण ऋत्वे सति जगन्वर् जगन्वर् भ्यां तस्य रेफस्य स्थाने हसिच सूत्रेण उत्वं भवति जगन्व उ भ्यां आद्गुण सूत्रेण गुणे सति जगन्वोभ्याम् इति रूपम् एकनिमेषः अत्र अन्यत् कार्यं कर्तव्यम् अस्माभिः मया अन्यत् कृतं वसु स्रंसु ध्वंसवर्णुहां दः वसु तत्र पदान्ते यः वस् प्रत्ययः वर्तते तस्य स्थाने दकारादेशः भवति वसु स्रंसु ध्वंसनुडुहां दः इति सूत्रेण अनुडुद्भ्यां यथा भवति तथैव अत्र अपि किं भविष्यति जगन्वद्भ्यां किं रूपं जगन्वद् जगन्वस् आसीत् तत्र सकारस्य स्थाने किं भवति
दकार आदेशः भवति पदान्ते। अतः जगन्वद्भ्यां रूपं ज्ञातमेतत् न ज्ञातं वा? जगन्वाद जगन्वद्भ्यां पूर्वमहं वसु स्रंसु ध्वंसनुडाहं दः इति सूत्रं न प्रयुक्तवान्, तस्य प्रवृत्तिरत्र भविष्यति। जगन्वद्भ्यां जगन्वद्भिः जगन्वद्भ्यां जगन्वद्भ्यः जगन्वद्भ्यां जगन्वद्भ्यः। इदानीं सप्तमी विभक्ते बहुवचने जगन्वस् प्रातिपदिकम् अग्रे वर्तते सु, जगन्वस् सु। केवलं किं कर्तव्यं? वसु स्रंसु ध्वंसनुडाहं दः इति सूत्रेण दकारादेशे सति जगन्वद् अग्रे सु, खरिच सूत्रेण चर्त्वे सति जगन्वत्सु जगन्वत्सु अग्रे हे जगन्वन् हे जगन्वांसौ हे जगन्वांसः। अनेन प्रकारेण रूपाणि भवन्ति। यद्यपि अत्र इतोपि एकेन प्रकारेण रूपाणि भवन्ति, विकल्पेन अत्र इडागमोऽपि भवति। वसु प्रत्यये परे सति किं भवति? विकल्पेन इडागम विधानाय सूत्रम् एकं वर्तते। यद्यपि अयं धातु अनिट् वर्तते, इडागमः न स्यात्। तथा च यद्यपि धातु सेड् भवेत्, ततोपि वस् प्रत्ययस्य इडागमः न भविष्यति। एकं सूत्रं गतं पूर्वं, नेड् वशि कृति, वशादौ कृति प्रत्यये परे सति इडागमो न भवति। ततोपि अत्र गम धातोः वसु प्रत्यये परे सति विकल्पेन इडागम विधानाय सूत्रमेकं वर्तते। विभाषा गम हन विद विषाम् इति सूत्रं वर्तते। इडागमे सति तत्र कीदृशानि रूपाणि भवन्ति इति भवति अत्र जिज्ञासा। वस् प्रत्ययः इडागमे सति इवस् प्रत्ययः भवति। कः प्रत्ययः? इवस् प्रत्ययः। पृष्ठे वर्तते जगम जगम इवस्। वसु प्रत्यये कित् वर्तते? अजादिश्च अस्ति इदानीम्। अतः गम हन जन खन घसां लोपः कीन्त्यनङि सूत्रेण उपधा भूतस्य आकारस्य लोपः भवति। जग्म किम् अभवत्? जग्म। अग्रे वर्तते इवस्, जग्मिवस्। किं प्रातिपदिकं? जग्मिवस्। पूर्वस्मिन् पक्षे किं प्रातिपदिकम् आसीत्? जगन्वस्। इदानीं वर्तते जग्मिवस्। जग्मिवस् प्रातिपदिकस्य रूपाणि कीदृशानि? जग्मिवान्। किं रूपं भवति? जग्मिवान्, जग्मिवांसौ, जग्मिवांसः, जग्मिवांसं, जग्मिवांसौ। अत्र जग्मिवसः इति रूपम्। अत्र सम्प्रसारणं तु न भविष्यति, यतः किं वर्तते? वसोः सम्प्रसारणं, भसंज्ञकस्य वसोः सम्प्रसारणं भवति। भविष्यति सम्प्रसारणं। सम्प्रसारणम् यदि भवेत् तदा इडागमः न भविष्यति। वस् प्रत्ययः तदानीं वलादिः तिष्ठेत् न। वस् प्रत्ययस्य वकारस्य स्थाने सम्प्रसारणे सति प्रत्ययः कः भवति? उस्। प्रत्ययः कः भवति? उस्। उस् इति प्रत्ययः वलादिर्वर्तते वा? न। अतः तत्र इडागमः न भविष्यति। अतः अस्मिन्नपि पक्षे पूर्ववत् एव रूपाणि जग्मुषः। किं रूपं? जग्मुषः। इत्युक्ते केवलं हलादौ प्रत्यये परे सति रूपभेदः, प्रथमा द्वितीया विभक्तौ च रूपभेदः। भ्यां तृतीयायाः विभक्तौ कीदृशानि रूपाणि? जग्मुषा, जग्मिवद्भ्यां, जग्मिवद्भ्यां। पूर्वमासीत् जगन्वद्भ्याम्, इदानीं वर्तते जग्मिवद्भ्याम्। इडागमपक्षे जग्मिवद्भ्यां, जग्मिवद्भिः, जग्मुषे, जग्मिवद्भ्यां, जग्मिवद्भ्यः, जग्मुषः, जग्मिवद्भ्यां, जग्मिवद्भ्यः, जग्मुषः, जग्मुषोः, जग्मुषाम्, जग्मुषां, जग्मुषी, जग्मुषोः, जग्मिवत्सु, जग्मिवत्सु। जग्मिवस् प्रातिपदिकं। सुप्रत्यये कृते सति वसु स्रंसु ध्वंसनुडाहं दः सूत्रेण दकारः, खरिच सूत्रेण दकारः। जग्मिवत्सु, हे जग्मिवन्, हे जग्मिवांसौ, हे जग्मिवांसः इति उभयप्रकारेण अस्य रूपाणि भवन्ति। भवन्तः श्वः अस्य रूपाणि लिखित्वा आनयन्तु। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।